रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकराळं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयशं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं खं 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 कल्पवृक्षं मणिमयमकुटं मायास्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि। इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम् इं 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 सिद्धियोगं नतजनसदयम् आर्यपूज्यार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अञ्चप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि। सं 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 साक्षिभूतं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्यगीतं सकलमुनिनुतं शास्त्रसम्पत्करीयं सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपं सं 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 सावधानं सकलदिशयशं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारम् हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमम् हं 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 अट्टहासं सुरवरनिलयं ऊर्ध्वरोमं कराळं हं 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 हंसहंसं सकलदिशयशं रामदूतं नमामि।